इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः इत्यत्र ऋतुः इति प्रथमं नाम। ऋतुशब्देन कालविशेषः उच्यते। वयं जानीमः अनेके ऋतवः सन्ति इति। विभिन्नाः कालाः उच्यन्ते। प्रकृते तु इदानीं यद्यपि कालविशेषं वदति अयं शब्दः, तथापि कालसामान्यम् अनेन उच्यते। ऋगतौ इति धातोः तुक् प्रत्ययः भगवान् कालस्वरूपः इति औपचारिकम् आरोपं कृत्वा ऋतुशब्देन भगवतः स्तुतिः क्रियते। ऋतवे नमः इति चतुर्थ्यन्तं पदं। ततः परं सुदर्शनः इति। सुदर्शनः इत्यत्र शोभनं दर्शनं यस्य सः सुदर्शनः इति विग्रहो वक्तव्यः। दर्शनशब्दस्य दृशिधातोः लुडन्तशब्दः अयं भवति। अतः ज्ञानम् इत्यर्थः। भावे ल्युट् अथवा करणे ल्युट् दृश्यते अनेन इति, तदानीं ज्ञानसाधनम् इत्यर्थः। एवं द्वेधा अर्थः सम्भवति। करणव्युत्पत्तिं कृत्वा दर्शनशब्दस्य नयनम् इत्यप्यर्थः सम्भवति, नेत्रम् इति। तर्हि शोभने सुन्दरे नेत्रे यस्य सः सुनेत्रः इत्यर्थे सुदर्शनः इति भगवतः नाम कर्तुं शक्यते। अथवा कर्मव्युत्पत्तिमपि कृत्वा अर्थो वक्तुं शक्यते। दृश्यते इति दर्शनः भक्तैः सुखेन दृश्यते इति, योगिभिः सुखेन दृश्यते इति सुदर्शनः इति शब्दः लभ्यते। युच् प्रत्ययः सुदर्शनाय नमः इति प्रयोक्तव्यम्। तदनन्तरं कालः इति पदं। तत्र पूर्वं ऋतुशब्दः प्रयुक्तः। ऋतुशब्दस्य कालसामान्यपरत्वम् आदाय पूर्वं व्याख्यानं कृतम्। इदानीं कालः इत्येव नाम आगतं। तर्हि अस्य अन्यः कश्चन अर्थो वक्तव्यः, वक्तुं शक्यते च। कथम् इत्युक्ते कलधातुः कलते इत्युक्ते गणयति इति वा परिच्छिनत्ति, परिच्छेदं करोति इत्यर्थः। अर्थं स्वीकृत्य परिच्छिनत्ति सर्वं, यः भगवान् सर्वं परिच्छिनत्ति गणयति परिमितं करोति इत्यर्थे कालः इति शब्दो लभ्यते। कलशब्दसङ्ख्यानयोः इति धातुं स्वीकृत्य तत्र घञ् प्रत्ययं दत्वा अयम् अर्थः वर्णितः। कालः इति शब्दः विवृतः। कालः कलयतामस्मि इति गीतायां भगवता स्वकीयं स्वरूपम् उपासनार्थं वर्णितं दृश्यते। तदपि योजयित्वा यदा स्वीकुर्मः तर्हि एतादृशार्थम् आदाय इदं नाम प्रयुक्तम् इति वयं चिन्तयितुं शक्नुमः। कालाय नमः इति प्रयोक्तव्यं। तदनन्तरं परमेष्ठी इति पृ धातोः अमच् प्रत्ययं कृत्वा परमशब्दः निष्पादनीयः। अयं शब्दः पूर्वमेव बहुवारम् आगतः। परमे प्रकृष्टे स्वकीये महिम्नि स्थातुं शीलम् अस्य इति परमेष्ठी इति शब्दस्य अर्थः वक्तव्यः। परमेष्ठी परमेष्ठिनौ परमेष्ठिनः, तत्र ताच्छील्यम् इत्यर्थे इनि प्रत्ययः, अत एव तथा अर्थो वक्तव्यः। स्थातुं शीलम् अस्य इति स्वकीये स्वरूपे परिणामं विना स्थातुं योग्यं स्वरूपं यस्य वर्तते सः परमेष्ठी इनि प्रत्ययः। स्था धातुः परमेष्ठिने नमः इति चतुर्थ्यां प्रयोक्तव्यं। ततः परं परिग्रहः इति परितः गृह्यते इति परिग्रहः। परितः चतुर्भ्यः प्रदेशेभ्यः सर्वस्मात् इत्यर्थः। ये भक्ताः भवन्ति तैः शरणार्थिभिः भक्तैः सर्वगतः भवान् सर्वत्र उपलभ्यः। भगवान् नोपलभ्यते इति कश्चित् प्रदेशो नास्ति ब्रह्माण्डे। अतः परितः गृह्यते, परितः लभ्यते इति परिग्रहः। परि इत्युपसर्गः, परिपूर्वकः, पूर्वकः ग्रहधातुः। ग्रहधातोः कर्मणि अप् प्रत्ययः, तेन परिग्रहः इति शब्दः अस्माकं लभ्यते। अथवा
प्रकारान्तरेणाप्यर्थः वर्ण्यते। परिगृह्णाति इति परिग्रहः। इदानीं कर्तरि अच् प्रत्ययः परिगृह्णाति भगवान्। भगवान् किं परिगृह्णाति इत्युक्ते भक्तैः अर्पितं पत्रं पुष्पं फलं तोयं यत्किञ्चित् भक्त्या अर्प्यते तद् भगवान् गृह्णाति इति प्रसिद्धं। स्वीकृत्य अनुगृह्णाति इति च। तस्मात् तस्मिन् अर्थे परिग्रहः इति शब्दः निष्पादनीयः। परिग्रहाय नमः। अनन्तरम् उग्रः इति उग्रः इत्युक्ते सर्वान् भीषयति, सर्वेषां भयं जनयति इत्युग्रः। ये द्रोहं कुर्वन्ति लोके तेषां भयं जननीयमेव कैश्चित्, तर्हि केनचित् जननीयम्। अतः तर्हि तत् कार्यं भगवान् करोति, अस्माकं भारो नास्ति, अतः उग्रः इति भगवान् उच्यते। भीषास्मात् वातः पवते भीषोदेति सूर्यः इत्यादि उपनिषत्सु उक्तं। सर्वं जगत् भगवद्भयात् प्रवर्तते इति उपनिषदेव अङ्गीकरोति। उग्र इत्यत्र उच समवाये इति कश्चित् धातुः, तस्य रन्नन्तत्वं निपातनवशात् लभ्यते। रन् इति अन्ते लभ्यते। उग्रः इति शब्दः आगच्छति। उग्राय नमः इति चतुर्थ्यां प्रयोक्तव्यम्। ततः परं संवत्सर शब्दः। संवसन्ति अस्मिन् भूतानि इति संवत्सरः अस्मिन् भगवति सर्वाणि भूतानि संवसन्ति तिष्ठन्ति इत्यर्थः। तम् उपसर्गपूर्वकात् वसधातोः तरन् प्रत्ययः तत्र तकारः आगच्छति। संवत्सरः इति लभ्यते। संवत्सराय नमः। तदनन्तरं दक्षः इति। दक्षशब्दस्य लोके समर्थः इति अर्थः प्रसिद्धः वर्तते। अवयवार्थस्तु कथं वक्तव्यः इति चेत् वर्धते इति। जगद्रूपेण वर्धते, सृष्ट्यादीनि करोति, क्षिप्रं करोति इति दक्षः। तत्र दक्षवृद्धौ इति धातुरस्ति। शैघ्र्यम् इत्यर्थेपि अयं धातुः वर्तते। एवञ्च अर्थद्वयं स्वीकृत्यापि अस्माभिः वर्णयितुं शक्यते। शीघ्रम् इति वृद्धिः इत्यर्थे उभयत्र अयं धातुरस्ति। तर्हि वर्धते इति वा शीघ्रं करोति इति वा कर्तृर्थे अच् प्रत्ययं कृत्वा दक्षः इति शब्दः निष्पादयितुं शक्यते। दक्षाय नमः चतुर्थ्यां भवति। अनन्तरं विश्रामः इति। श्रमु धातुः। तपः इत्यर्थे खेदः इत्यर्थे दुःखम् इति अर्थद्वये श्रमु धातुः अस्ति। अस्माकं परिश्रमः इति शब्दः प्रसिद्धः लोके। बहु परिश्रमं करोति इत्युक्ते आयासं करोति, विशेषेण यत्नं कृत्वा साधयितुम् उद्युङ्क्ते इत्यर्थः। एवञ्च तपः इति तपः करोति इत्येव, तत्र विशिष्य उद्यमं करोति इत्युक्ते तपः करोति इति वदामः। तर्हि तपः इत्यर्थस्तु आगतः। एवमेव अत्यन्तं श्रान्तः, श्रमम् अनुभवति इत्युक्ते क्लेशम् अनुभवति इत्यर्थे अपि अयं धातुः प्रयुज्यते। तथा च धातोरर्थद्वयमपि लोके प्रसिद्धं। श्रमु धातोः ततः घञ् प्रत्ययं कृत्वा वि इति उपसर्गं पूर्वं योजयित्वा विश्रामः इति शब्दः सम्पादयितुं शक्यते। प्रकृते विश्रामशब्दस्य मोक्षः इत्येव अर्थवर्णने दोषो नास्ति। विगतः श्रमः यस्मात् सर्वोऽपि श्रमः निवृत्तः। कस्याम् अवस्थायाम् इत्युक्ते मोक्षावस्थायामेव दुःखानाम् अत्यन्तनिवृत्तिर्भवति इति कृत्वा सः मोक्षः विश्रामशब्देन उच्यते इत्यपि व्याख्यानं कुर्वन्ति। तत् करोति इत्यर्थे पुनः अच् प्रत्ययः। तर्हि मोक्षं करोति, विश्रमं करोति इत्यादि अर्थो लभ्यते विश्रामः इत्यस्य। विश्रामाय नमः इति प्रयोक्तव्यम्। अनन्तरं विश्वदक्षिणः इति। विषधातोः क्वन् प्रत्यये विश्वम् इति शब्दः बहुवारम् उक्तः। एवं दक्षधातोः इनन् प्रत्ययः, तेन दक्षिणः इति शब्दो भवति। विश्वस्मात् दक्षिणः विश्वदक्षिणः। दक्षिणशब्दस्य समर्थः शक्तः इत्यर्थः। एवञ्च विश्वस्मात् दक्षिणः सर्वस्मादपि सर्वेषामपेक्षयापि अत्यन्तशक्तः इत्यर्थः विवक्षितश्चेत् इत्थं विग्रहो वक्तुं शक्यते। विश्वस्मात् दक्षिणः सर्वेषामपेक्षया अत्यन्तशक्तः इति। अथवा विश्वेषु दक्षिणः, विश्वेषु कार्येषु
समर्थः इति वा विश्वदक्षिणः इति शब्दः कर्तव्यः। विश्वदक्षिणाय नमः इति चतुर्थ्यां प्रयोगः भवति।